श्री परमात्मने नमः। गुरुवायुपुराधीशं विष्णुं नारायणं हरिं वासुदेवं जगन्नाथं कृष्णं वन्दे जगद्गुरुं। हरिः ओम् श्रीगुरुभ्यो नमः। हरिः ओम्। శ్రీమన్నారాయణీయము దశమ స్కంధ పరిచ్ఛేదము 63వ దశకము గోవర్ధనోద్ధరణము. దదృశిరే కిల తత్క్షణమక్షతః తనితజృంభితకంపితదిక్తటాః సుషమయా భవదంగతులాం గతా వ్రజపదోపరివారిధరాస్త్వయా విపులకరకమిశ్రైస్తోయధారానిపాతైః दिशि दिशि पशुपानां मण्डले दण्ड्यमाने कुपितहरिकृतान्नः पाहि पाहीति तेषां वचनमजितशृण्वन् मा बिभीतेत्यभाणीः। कुल इह खलु गोत्रो दैवतं गोत्रशत्रोः विहतिमिह सरुन्ध्यात् को नु वः संशयोऽस्मिन् इति सहसितवादी देव गोवर्धनाद्रिम् त्वरितमुदमुमूलो मूलतो बालदोर्भ्यां तदनु गिरिवरस्य प्रोद्धृतस्यास्य तावत् सिकतिलमृदुदेशे दूरतो वारितापे परिकरपरिमिश्रान्धेनुगोपानधस्तात् उपनिदधदधत्था हस्तपद्मेन शैलम् भवति विधृतशैले बालिकाभिर्वयस्यैः अपि विहितविलासं केळिलापादिलोले सविधमिलितधेनूरेकहस्तेन कण्डू यति सति पशुपालास्तोषमैषन्त सर्वे अतिमहान् गिरिरेष तु वामके करसरोरुहितं धरते चिरं किमिदमद्भुतमद्रिबलन्विति त्वदवलोकिभिराकथि गोपकैः अहह धार्ष्ट्यममुष्यवटोर्गिरिं व्यथितबाहुरसावरोपयेत् इति हरिस्त्वयि बद्धविगर्हणो दिवससप्तकमुग्रमवर्षयत् अचलति त्वयि देवपदात्पदं गलितसर्वजले च घनोत्करे अपहृते मरुतां पतिः त्वदभिशङ्कितधिः समुपाद्रवत् शममुपेयुषि वर्षभरे तदा पशुपधेनुकुले च विनिर्गते भुवि विभो समुपाहितभूधरः प्रमुदितैः पशुपैः परिरेभिषे धरणिमेव पुरा धृतवानसि क्षितिधरोद्धरणे तव कश्रमः इति नुतस्त्रिदशैः कमलापते गुरुपुरालय पालय मां गदात्